अथ एकषष्ठितमः सर्गः। वनं गते धर्महृदे रामे रमयताम्बरे, कौशल्या रुदती चार्ता भर्तारमिदमब्रवीत्। यद्यपि त्रिषु लोकेषु प्रथितं ते महद्यशः, सानुक्रोशो वदान्यश्च प्रियवादी च राघवः। कथं नरवरश्रेष्ठ पुत्रौ तौ सह सीतया, दुःखितौ सुखसंवृद्धौ वने दुःखं सहिष्यतः। सा नूनं तरुणी श्यामा सुकुमारी सुखोचिता, कथमुष्णं च सीतं च मैथिली विसहिष्यते। भुक्त्वा शनं विशालाक्षी सूपदंशान्वितं शुभं, वन्यं नैवारमाहारं कथं सीतो सीतापभोक्ष्यते। गीतवादित्रनिर्घोषं श्रुत्वा शुभसमन्विता, कथं क्रव्यादसिंहानां शब्दं श्रोष्यत्यशोभनम्। महेन्द्रध्वजशङ्काशः क्वनुशेते महाभुजः, भुजं परिघसङ्काश मुपाधाय महाबलः। पद्मवर्णं सुकेशान्तं पद्मनिश्वासमुत्तमं, कदा द्रक्ष्यामि रामस्य वदनं पुष्करे क्षणम्। वज्रसारमयं नूनं हृदयं मे न संशयः, अपश्यन्त्यानतं यद्वै फलतीदं सहस्रधा। यत्त्वया करुणं कर्म व्यपोह्य मम बान्धवाः, निरस्ताः परिधावन्ति सुखार्हा कृपणाबने। यदि पञ्चदशे वर्षे राघवः पुनरेष्यति, जह्याद्राज्यं च कोशं च भरतो नोपलक्ष्यते। भोजयन्ति किल श्राद्धे केचित् स्वानेव बान्धवान्, ततः पश्चात् समीक्षन्ते कृतकार्या द्विजोत्तमान्। तत्र ये गुणवन्तश्च विद्वांसश्च द्विजातयः, न पश्चात्तेऽभिमन्यन्ते सुधामपि सुरोपगाः। तत्र ये गुणवन्तश्च विद्वांसश्च द्विजातयः, न पश्चात्तेऽभिमन्यन्ते सुधामपि सुरोपमाः। ब्राह्मणेष्वपि वृत्तेषु भुक्तशेषं द्विजोत्तमाः, नाभ्युपेतुमलं प्राज्ञाः शृङ्गच्छेदमिवर्षभाः। एवं कनीयसा भ्रात्रा भुक्तं राज्यं विशाम्पदे, भ्राता ज्येष्ठो वरिष्ठश्च किमर्थं नावमन्यते। न परेणाहृतं भक्ष्यं व्याघ्रः खादितुमिच्छति, एवमेव नरव्याघ्रः परलीढं न मन्स्यते। हविराज्यं पुरोडाशः कुशायूपाश्च खादिराः, नैतानि यातयामानि कुर्वन्ति पुनरध्वरे। तथा ह्यात्तमिदं राज्यं हृतसारां सुरामिव, नाभिमन्तुमलं रामो नष्टसोममिवाध्वरम्। नैवं विधमसत्कारं राघवो मर्शयिष्यति, बलवानिवशार्दूलो बालधेरभिमर्शनम्। नैतस्य सहिता लोका भयं कुर्युर्महामृदे, अधर्मं त्विह धर्मात्मा लोकं धर्मेण योजयेत्। नन्वसौ काञ्चनैर्वाणैर्महावीर्यो महाभुजः, युगान्त इव भूतानि सागरानपि निर्दहेत्।
न तादृशः सिंहबलो वृषभाक्षो नरऋषभः स्वयमेव हतः पित्रा जलजेनात्मजो यथा। द्विजातिचरितो धर्मः शास्त्रे दृष्टः सनातनैः यदि ते धर्मनिरते त्वया पुत्रे विवासिते। गतिरेका पतिर्नार्या द्वितीया गतिरात्मजः तृतीया ज्ञातयो राजंश्चतुर्थी नैव विद्यते। हतं त्वया राष्ट्रमिदं सराज्यम् हतास्म सर्वाः स मन्त्रिभिश्च हता सपुत्रास्मि हताश्च पौराः सुतश्च भार्या च तव प्रहृष्टौ। इमां गिरं दारुणशब्दसंहिताम् निशम्य रामेति मुमोह दुःखितः ततः स शोकं प्रविवेश पार्थिवः स्वदुष्कृतं चापि पुनस्तथा स्मरत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे एकषष्ठितमः सर्गः।